మరికాసేపట్లోనే విశ్వనాథునికి కోటి బిల్వార్చన జరుపుకోనున్న ఈ శుభతరుణాన ఈ ప్రాంగణాన్ని వేద మంత్రాలతో ప్రతిధ్వనింపచేసినటువంటి హైదరాబాద్ గుడిమల్కాపూర్ నుంచి విచ్చేసిన శ్రీమాత వేద పాఠశాల వేద విద్యార్థులకు ధన్యవాదాలు తెలియజేసుకుంటున్నాం. ఈరోజు ఒకటి కాదు, రెండు పర్వదినాలున్నాయి. ఒకటి మనందరికీ తెలుసు, కార్తీక రెండవ సోమవారం. రెండవది ప్రదోష వ్రతం. ప్రతి మాసంలోని శుక్ల కృష్ణ పక్షాల్లో సాయం సంధ్య వేళలో త్రయోదశి తిథి ఉంటే ఆ రోజున ప్రదోష వ్రతంగా వ్యవహరిస్తాం. ఇప్పుడున్నది త్రయోదశి తిథి కాబట్టి ఈరోజు ప్రాంగణంలో కొలువు తీరారు కోటిలింగేశ్వరుడు. కోటిలింగేశ్వరుడితో పాటు ప్రదోషకాలాభిషేకం చేయాల్సిందిగా నందీశ్వరునికి అర్చక వరేణ్యులకు మనవి. ఆ తరువాత నందీశ్వరునికి విశేష అలంకారం కూడా జరుగుతుంది. దర్శించి తరించండి. ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. శంభవే శంభవే నమః. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవ ఉదోత ఇషవే నమః. నమస్తే అస్తు తన్వనే బాహుభ్యాముదతే నమః. యా చైషుశ్వతమా శివం బభూవతే ధనుః. శివా శరవ్యాయా త్వదయా నోరుతమడయా యా తే రుద్రశివా తనోరఘోరాపాపకాశిని తయా నస్తనువాసन्तమయా గిరిశంతాభిచాకశీः యామిషం గిరిశంతహస్తే బిభర్ష్యస్తవే శివాంగిరిత్రతాం గురు మాహి గుంసేః పురుషం జగత్ శివేన వచసా త్వా గిరిశాच्छా వదామసి యథా నः सर्वमिज्जगदधिक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो देव्योऽभिषक् अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरणौतपभृस्वमङ्गलः ये चेमागो रुद्राभितो रक्षुश्रुताः सहस्रशो वैशाखो हेडयीमहे असौ यो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादशन्नदशन्नदहार्यः उदैनं विश्वा भूतानि स दुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढिसे अथो ये अस्य सत्त्वानो हन्तेभ्यो कर्णमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो भव अवदत्यधनुस्त्वगुं सहस्राक्षशते सुखे निषेद्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनुः कमर्दिनो विशल्यो बाणवागुं उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मेषष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्वागधायानाततागधृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशून् पतये नमो नमः सस्मिञ्जराय तुषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वालिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दगते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाभिभ्यो जिघागुं सद्भ्यो मुष्टदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रगृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रजिदधानेभ्यश्च वो नमो। आयुच्छद्भ्यो वज्रद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमासीनेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमोऽर्थिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जुष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शिखण्डाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय च सुमदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्रजाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवा प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च अभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः सुताय च सुसेनाय च नमो दुर्भ्याय च हन्याय च नमो धृष्णवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुचिमते च नमस्तीक्ष्णेशवे च विजने च नमः स्वागताय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वेदन्ताय च नमः कोप्याय च वत्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ऐथ्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीकचे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्याय च फेन्याय च नमः च प्रभाक्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगोशिराय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च केक्याय च नमः काट्याय।